श्री आदित्य हृदय स्तोत्रम्। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता। ओम बीजं रश्मिमतिरिति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्ययादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजते प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां
वेदासकृतवश्यैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व ईशानभिः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यनारायण स्तोत्रम् प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योदिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम् तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्
मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमणे निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ श्री आदित्यहृदय स्तोत्रम् ओम अस्य श्री आदित्यहृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्यहृदय भूतो भगवान् ब्रह्मा देवता ओम बीजं रश्मिमतिरिति शक्तिः ओम तत्सवितुरित्यादि गायत्री कीलकम् निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवम् सर्वमंगलमांगल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शंखः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः
तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः। तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्तेष वैभूतं तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदासकृतवश्यैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एषारविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव। पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि। एवमुक्ता तदागस्तु जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविर्वदन् निरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः। निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यनारायण स्तोत्रम्। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते। स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम्। यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा। प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूयते नेन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु। यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्।
यत्प्रभासान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योधि सत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम् तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमणे निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ श्री आदित्यहृदय स्तोत्रम् ओम अस्य श्री आदित्यहृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्यहृदय भूतो भगवान् ब्रह्मा देवता ओम बीजं रश्मिमतिरिति शक्तिः ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश
तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्ययादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्यैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यनारायण स्तोत्रम् प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां
कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योदिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम् तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमो द्युमणे निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ श्री आदित्य हृदय स्तोत्रम् ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतो
भगवान् ब्रह्मा देवता। ॐ बीजं रश्मिमतिरिति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकं निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्ययादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्यैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्
नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यनारायण स्तोत्रम्। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहं सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योधि सत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहम् तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादिनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं
आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे सहस्ररसमये तुभ्यं घृणिने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमणे निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतो धस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ श्री आदित्य हृदय स्तोत्रम् ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता ओम बीजं रश्मिमतिरिति शक्तिः ओम तत्सवितुरित्यादि गायत्री कीलकं निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः
नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामेकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्यैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषारभिः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यनारायण स्तोत्रम् प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयते नेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात्
तं सूर्यं प्रणतोऽस्म्यहं मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहं य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योधि सत्येवं तं सूर्यं प्रणतोऽस्म्यहं रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहं तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहं प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहं मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमणे निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः अवयोरन्तरं नास्ति चैवां संचित् सुखात्मकौ श्री आदित्यहृदय स्तोत्रम् ओम अस्य श्री आदित्यहृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः श्री आदित्यहृदय भूतो भगवान् ब्रह्मा देवता ओम बीजं रश्मिमतिरिति शक्तिः ओम तत्सवितुरित्यादि गायत्री कीलकम् निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राम मगस्तु भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः
पितरो वसवः साध्या ह्यसनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्ययादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदासकृतवश्यैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं वधिष्यसि एवमुक्ता तदागस्तु जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यनारायण स्तोत्रम् प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहं सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्मा यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽस्यस्तं सूर्यं प्रणतोऽस्म्यहम्
बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहं। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहं। यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजा प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहं। सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहं। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहं। यत्प्रभासान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्मा श्रुतिर्भिर्गीयते मुहुः एवमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहं। मृत्युर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहं। य ओमेति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं योधि सत्येवं तं सूर्यं प्रणतोऽस्म्यहं। रज्जुसर्पस्य यर्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्त्वरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं। यथैकस्मिन् द्विवचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास तं सूर्यं प्रणतोऽस्म्यहं। तथैव व्योम्निनीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहं। प्रद्योतनाशखद्योतो लोकबन्धुस्त्रयीं तनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहं। मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूषणे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेधसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्यमयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशां। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतो धस्तथोर्ध्वतः वामस्तसव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। अवयोरन्तरं नास्ति चैवां सञ्चित् सुखात्मकौ।